कालिन्दे तटविपिनसङ्गीतकरवो मुदा गोपीनारी वदनकमलास्वादमधुपः। रमा शम्भु ब्रह्मामरपतिगणेशार्चितपदो जगन्नाथस्वामी नयनपथगामी भवतु मे। भुजे सव्ये वेणुं शिरसि शिखिपिञ्छङ्कटितटे दुकूलं नेत्रान्ते सहचरकटाक्षं विदधते। सदा श्रीमद्वृन्दावनवसति लीलापरिचयो जगन्नाथस्वामी नयनपथगामी भवतु मे। महाम्भोदे स्थिरे कनकरुचिरे नीलशिखरे वसन् प्रासादान्तः सहजबलभद्रेण बलिना सुभद्रा मध्यस्थः सकलसुरसेवा।